सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। मधुरवचनानि। कस्मिंश्चित् नगरे विजयरामनामकः कश्चन महाधनिकः वसति स्म। सः अत्यन्तं लोभी आसीत्। सुमहत् प्राप्तं चेदपि इतोपि आवश्यकम् इति वाञ्छति स्म सः। सम्पत्तेः सङ्ग्रहणं तस्य विकृतः स्वभावः आसीत्। एकदा कश्चन साधुः विजयरामस्य गृहम् अतिक्रम्य गच्छन् आसीत्। तदा सः गृहसमीपस्थात् उद्यानात् कस्यचित् पक्षिणः मधुरं गानं श्रुतवान्। सः पक्षी एकस्य वृक्षस्य उपरि उपविश्य गायन् आसीत्। साधुः गानस्य समाप्तिपर्यन्तं तत्रैव स्थितवान्। सः अत्यन्तं सन्तुष्टः। साधुः गृहस्य स्वामिनः समीपं गतवान्। स्यूतात् एकं सुवर्णनाणकं निष्कास्य विजयरामाय दत्तवान्। एतत् नाणकं तु भवतः उद्याने वसतः पक्षिणः गानस्य निमित्तम्। कृपया अनेन फलानि बीजानि पक्षिणः प्रियखाद्यानि च क्रीणातु। अहं तु अत्यन्तम् आनन्दितः अस्मि एतस्य मधुरगानस्य श्रवणात् इति उक्तवान् च। सुवर्णनाणकस्य दर्शनेन विजयरामस्य मुखस्य कान्तिः अवर्धत। सः चिन्तितवान्, एषः तु महामूर्खः इति भाति। निश्चयेन महती सम्पत्तिः स्यात् एतस्य। तत्सर्वं प्राप्तुं कश्चन मार्गः ज्ञातव्यः इति। अनुक्षणं सः साधुम् उक्तवान्, एतत् सर्वथा अपर्याप्तं। मम पक्षिणः गानश्रवणाय अहं 100 सुवर्णनाणकानि विदधामि। अतः अवशिष्टं ददातु इदानीम् इति। एवं चिन्ता न करणीया। कृपया मया सह आगच्छतु मम वासस्थानम्। अहं दास्यामि इति उक्तवान् सः साधुः। तौ अनुक्षणं ततः प्रस्थितवन्तौ। अद्य मया विना परिश्रमं प्रभूतं धनं प्राप्यते इति चिन्तयन् सः लोभी नितरां सन्तुष्टः। मार्गे सः साधुः अवदत्, मम समीपे न केवलं सुवर्णनाणकानि अपि तु वज्रमौक्तिकमाणिक्यादीनि बहूनि अमूल्यानि रत्नानि च सन्ति। अहं तानि भवते प्रदास्यामि भवतः उद्यानस्य पक्षिणः मधुरगानश्रवणाय। भगवान् तं पक्षिणं दीर्घेन आयुषा अनुगृह्णातु इति। विजयरामस्य सन्तोषस्य मितिः एव न आसीत्। सः सङ्कोचं विना मार्गे एव नृत्यं कर्तुम् इष्टवान्। अचिरात् एव तौ एकं मन्दिरं प्राप्तवन्तौ। साधुः उक्तवान्, अहम् अत्रैव मन्दिरस्य एकस्मिन् कोणे वसामि। ततः एतावत्पर्यन्तं साहचर्यं दत्तम् इत्यतः भवते अनेके धन्यवादाः। भगवान् भवन्तम् आशिषा अनुगृह्णातु इति। विजयरामः तु हे इति सम्बोध्य तं पृष्टवान्, भवता दीयते इति उक्तस्य सुवर्णाभरणस्य का कथा इति। साधुः विजयरामस्य वचनं श्रुत्वा उच्चैः हसन् भवतः उद्यानस्थः पक्षिः अगायत्। तत् गानं श्रुत्वा अहं सन्तुष्टः। आगमनमार्गे मया भवतः प्रियाणि मधुराणि वचनानि उक्तानि। तेषां श्रवणात् भवान् अपि सन्तुष्टः। मया सन्तोषः प्राप्तः, पुनः भवते दत्तः च। इतः परं मया किं वा दातव्यं? दातव्यं तु किमपि न अवशिष्टम् इति उक्त्वा मन्दिरस्य अन्तः गतवान्। एतेन विजयरामः समीचीनं पाठं पठितवान्। शिरः अवनमय्य सः ततः गृहं प्रति गतवान्।